सूरेंद्र तीर्थ स्वामी जी के द्वारा अब सभी भारतवासियों एवं उड़पी के जनता की तरफ से प्रतिनिधि रूप में हम सभी के हृदयों में हृदय सम्राट हमारे परम प्रिय माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी को सम्मान का कार्य प्रारंभ हो रहा है आप सभी इस ऐतिहासिक समय के लिए उपस्थित हैं ಸನ್ಮಾನ್ಯ ನರೇಂದ್ರ ಮೋದಿಜಿಯವರಿಗೆ ಪರಮಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಶ್ರೀಕೃಷ್ಣ ಮುಖ್ಯಪ್ರಾಣ ದೇವರ ಅನುಗ್ರಹ ರೂಪವಾದ ವಿಶಿಷ್ಟವಾದ ಬಿರುದು ಭಾರತ ಭಾಗ್ಯ ವಿಧಾತ ಎಂಬುವ ಬಿರುದಿನೊಂದಿಗೆ ಸನ್ಮಾನವನ್ನ ಮಾಡ್ತಾ ಇದ್ದಾರೆ ಸನ್ಮಾನ ಪತ್ರ रक्षा कवच के रूप में रक्षा कंकणद मूलक राष्ट्र रक्षण दीक्ष पूज्य श्री पादता आज राज्य की रक्षा राष्ट्र रक्षा के लिए रक्षा कवच जी महाराज हमारे माननीय प्रधानमंत्री जी के हस्तों में अब सम्मान भारत भारत बोलो भारत ಭಗವಾನ್ ಕಾ ಚಿತ್ರಪಟ ಮುತ್ತಿನ ಕವಚದ ಕೃಷ್ಣನ ಸುಂದರವಾದ ಮೂರ್ತಿಯನ್ನ ನೀಡ್ತಾ ಇದ್ದಾರೆ ಕೃಷ್ಣನ ಕೈಯಲ್ಲಿ ಕಂಗೊಳಿಸುವ ಮಂಥಾನ ಮಂಥಾನವನ್ನ ನೀಡಿ ಪೂಜೆ ಶ್ರೀಪಾದಂಗಳವರು ಸನ್ಮಾನಿಸ್ತಾ ಇದ್ದಾರೆ ಗೌರವಿ ಪ್ರತಿಷ್ಠಾಕ ಪ್ರತೀಕ ಭಾರತೀಯ ಪಗಡಿ ಶಿರ್ಪರ್ ಶಿರೋಮಾನ್ಯ ವಿಶಿಷ್ಟವಾದ ಅಲಂಕೃತವಾದ ಕೃಷ್ಣನ ನವಿಲು ಇರುವಂತಹ ಕಿರೀಟವನ್ನ ಪೇಟವನ್ನ ಇಟ್ಟು ಪೂಜೆ ಶ್ರೀಪಾದಂಗಳವರು ಸನ್ಮಾನಿಸ್ತಾ ಇದ್ದಾರೆ ಕಾರ್ಯಕ್ರಮದ ಪ್ರಧಾನವಾದ ಘಟ್ಟ ನಮ್ಮೆಲ್ಲರ ಪ್ರೀತಿಯ ವಿಶ್ವ ನಾಯಕರಾದಂತಹ ಪ್ರಧಾನಮಂತ್ರಿಗಳ ಸಮಕ್ಷಮದಲ್ಲಿ ಅವರ ಜೊತೆಯಲ್ಲಿ ಪುರುಷೋತ್ತಮ ಯೋಗದ ಪಠನೆ ಈಗ ಪ್ರಾರಂಭವಾಗ್ತಾ ಇದೆ ಎಲ್ಲರೂ ಕೂಡ ಶ್ರದ್ಧೆಯಿಂದ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತೆಯ ಹದಿನೈದನೇ ಅಧ್ಯಾಯದ ಪುರುಷೋತ್ತಮ ಯೋಗದ ಪಠನೆಯಲ್ಲಿ ನಾವು ನೀವೆಲ್ಲರೂ ಭಾಗವಹಿಸೋಣ ಭಗವದ್ಗೀತಾ ಸಾಮೂಹಿಕ ರೂಪಸೆ जब महायज्ञ के रूप से यह ध्वनि हम सभी एक साथ भारत के नेतृत्व हृदय सम्राट माननीय श्री प्रधानमंत्री नरेंद्र मोदी जी के साथ में यह पुरुषोत्तम अध्याय का सामूहिक पठन प्रारंभ करने जा रहे हैं तो मूलमध शाकम् प्राहुरव्ययम् छन्दामि यस्य वर्णानि यस्तम् वेदत वेदविद अधः प्रसृता तस्य शाखाः गुणप्रवद्धाविषयप्रवाणाः अधश्च मूलान्य ेन मनुष्ययोगे न लोपमेन ततोपशत्रे नो न गावन्न सम्प्रयित्वा अश्वत्तमेन स्वविरो न मूलम् अतङ्गशक्रेण श्रेण हित्वा ततः परम् दत्तवारिद्रव्यम् यस्मिन् गतानि निवर्तन्ते भूयाः तमेव कार्यम् पुरुषम् वर्तते यतः प्रवृत्तिप्रदा पुराणे निर्माणमोहाविदम् न दोषा ुप्तसङ्गे कश्चन्द्रमोरा परमव्ययम् गर्भाशयते सूर्यो यत यद् गत्वा निवर्तन्ते तदर्थमरपरमा मम देवांशो देवयोगे जीवो मम षष्ठानिन्द्रियाणि प्रस्तानि करोते श्रीरं जाषे या निर्णते च ग्रजे देवानि सञ्जाते कर्शनम् च रसनम् प्राणमेवता अनुष्ठायमनस्कायम् रिषयानुपसेवये अपुराणम् तृणम् वा ते भुञ्जानम् वा गुणान्वितम् विमोधानानुपश्रन् पश्यन् न्दो योगिनश्चैलम् पश्यन्त्यात्मन्यवस्थिरम् जगन्तो शकशालाहो नैलम् पश्यन्त्य चेतसा यदा विद्यगतम् जेतु जगदधाशयचेतिलम् जगभूतानि धारयाम्यमोज पुष्णामि दोषे सर्वा सोमो भोकार अहम् वैश्वानरो भूत्वा प्राणिनाङ्गमाश्रम प्राणापानसमायुक्तः चतुर्विधम् सर्वस्य नाम प्रकृतम् निवेष्टो मत्तः परङ्गैश्च सर्वैरमेव वैर्यो वेदान्त ोत्तर उच्चरे उत्तमः पुरुषस्वन्यः परमाद्युजारो लोकत्रयमाविश धिमस्तव्येश्वरः यस्माचरमवेदोऽहम् अध्वरागपिषोत्तमः प्रतितः पुरुषोत्तमः यो मामेव मतम् मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति मा सर्वभावेन भारत इति गोचरमम् शास्त्रम् इदमुक्तम् मया नः एन भूत्वा बुद्धिमान्या ारत ॐ नरिति श्रमद्भगवती आसो उपनिषत्सो ब्रह्मविद्याया योगशास्त्रे